Morning and जय श्री कृष्ण दीदी। हा, जय श्री कृष्ण। दीदी, व्हिडिओ चालू करू शकता? हो, करतो, एक मिनिट हा। हा दीदी। ओके। हो, ओके, घ्या, चालू करा। जय श्री हा, जय श्री कृष्ण। ओम विश्व विष्णुर्वट वषट्कारो भूतभव्य भवत प्रभु भूतकृत भूतभो भृद्भो भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमांगतिः अव्यय पुरुष साक्षी क्षेत्रज्ञोक्षर एव च योगो योगविदान्नेता प्रधान पुरुषेश्वरः नारसिंह वपु श्रीमान केशव पुरुषोत्तमः सर्वशर्वशिवस्थाणुर्भूतादिर्निधिरव्ययः संभवो भावनो भर्ता प्रभव प्रभुरीश्वरः स्वयंभू शंभुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभोरमरप्रभुः विश्वकर्मा मनुस्रष्टा स्थविष्ट स्थविरो ध्रुवः अग्राह्य शासनः कृष्णो रोहिताक्ष प्रतदनः प्रभूतस्त्रीकुब्धां पवित्रं मंगलम परम ईशान प्राणद प्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भी भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्ष कृतज्ञ कृतिरात्मनवान् सुरेश शरणं शर्म विश्वरेता प्रजाभवः अहं संवत्सरो व्याल प्रत्यय सर्वदर्शनः सुरेश अजः सर्वेश्वर सिद्धः सर्वादिरच्युतः वृषक पिरमेयात्मा सर्वयोग विनिश्रुतः वसुर्वसुमना सत्यः समात्मा सम्मितः समः अमोघ पुंडरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रु विश्वयोनिः शुचिश्रवाः अमृत शाश्वत स्थाणुर्वराहो वरारोहो महातपाः सर्वगः सर्वविद्भानुर् विश्वक्सेनो जनार्दनः वेदो वेदविदाव्यङ्गो वेदांगो वेदवित् कविः लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूह चतुर्द्रष्टश्चतुर्भुजः भ्राजीर्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः उपेन्द्रो क्वामनः प्रांशुरमोघशुचिरूर्जितः अतीन्द्रियः संग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान अमे आत्मा महाद्रिधुक् महेश्वासा महीभर्ता श्रीनिवास सतांगतिः अनिरुद्ध सुरानंदो गोविंदो गोविदांपतिः मरीचिर्मदमनोहंस सुपर्णो भुजगोत्तमः। हिरण्यनाभः सुतपा पद्मनाभः प्रजापतिः। अमृतः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः। अजो दुर्मर्षणशास्ता विश्रुतात्मा सुरारिहा। गुरुर्गुरुत्तमो धाम सत्यः सत्यपराक्रमः। निमिषो निमिषः स्रग्वी वाचस्पतिरुदारधिः। अग्रणीर्ग्रामिणी श्रीमान् न्यायो नेता समीरणः। सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात्। आवर्तनो निवृत्तात्मा संवृत्तः संप्रवर्धनः। अहः संवर्तको वह्निरनिलो धरणीधरः। सुप्रसाद प्रसन्नात्मा विश्वदृग् विश्वभुग् विभुः। सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः। असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः। सिद्धः सिद्धार्थः सिद्धः संकल्पः सिद्धिदः सिद्धिसाधनः। वृषहि वृषभो विष्णुर्वृषभ पर्वा वृषोदरः। वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः। सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः। नैकरूपो बृहद्रूपः शिपिविष्टप्रकाशनः। ओजस्तेजो द्युतिधर प्रकाशात्मा प्रतापनः। वृद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः। अमृताशुद्भो भानुः सुरेश्वरः। औषधै जगतः सेतुः सत्यधर्मपराक्रमः। भूतभव्यभवन्नाथ पवन पावनो नलः। कामः कामकृत्कान्तः कामप्रदः प्रभुः। युगाधिकृतयुगावर्तो नैकमायो महाशनः। अदृशो व्यक्तरूपश्च सहस्रजिदनन्तजित्। इष्टो विशिष्टः शिष्टेशः शिखण्डी नुषो वृषः। क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः। अच्युत प्रथित प्राण प्राणदो वासवानुजः। अपाननिधिराधिष्ठान धिष्ठानम् अप्रतपम् अप्रमतप्रतिष्ठितः। स्कन्दस्कन्दधरो धूर्यो वरदो वायुवाहनः। वासुदेवो बृहद्भानुर् आदिदेवः पुरन्दरः। अशोकस्तारणस्तारः शौर्यजनेश्वरः। अनुकूलशतावर्तः पद्मी पद्मनिभेक्षणः। पद्मनाभोरविन्दाक्ष पद्मनाभशरीरभृत्। महर्धिक्रुद्धो वृद्धात्मा महाक्षो गरुडध्वजः। अतुलशरभो भीमः समयज्ञो हविर्हरिः। सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः। विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः। महीधरो महाभागो वेगवानमिताशनः। उद्भवक्षोभणो देवः श्रीगर्भः परमेश्वरः। करणं कारणं कर्ता विकर्ता गहनो गुहः। व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः। परर्धिः परमस्पष्टस्तुष्टपुष्टः शुभेक्षणः। रामो विरामो विरजो मार्गो नेयो नयो नयः। वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः। वैकुंठ पुरुष प्राण प्राण प्राणद प्रणव पृथु। हिरण्यगर्भ शत्रुघ्नो व्याप्तो वायुरधोक्षजः। ऋतुसुदर्शनः काल परमेष्ठी परिग्रहः। उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः। विस्तार स्थावर स्थाणु प्रमाणं बीजमव्ययम्। अर्थोऽनर्थो महाकोशो महाभोगो महाधनः। अनिर्विण्णस्थविष्ठो भूर्धर्मयूपो महामखः। नक्षत्रनेमी नक्षत्री क्षमः क्षामः समीहनः। यज्ञ इज्जो महेज्यश्च क्रतुः सत्रं सतांगतिः। सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम्। सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत्। मनोहरो जितक्रोधो वीरबाहुर्विदारिणः। स्वपनस्ववशो व्यापी नैकात्म नैककर्मकृत्। वत्सरो वत्सलो वत्सी रत्नगर्भी धनेश्वरः। धर्मकृद्धर्मी सदसत्क्षरमक्षरम्। अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः। गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः। आदिदेवो महादेवो देवेशो देवभृद्गुरुः। उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः। शरीरभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः। सोमपो मृतपः सोम पुरुजित् पुरुषोत्तमः। विनयो जय सत्यसन्धो दाशार्हः सात्वतां पतिः। जीवो विनयिता साक्षी मुकुंदो मितविक्रमः। अंबो निधिरनांतात्मा आमहो दधिक्षयोऽन्तकः। अजो महर्ह स्वाभाव्यो जितामित्र प्रमोदनः। आनंदो नंदनो नंदः सत्यधर्मा त्रिविक्रमः। महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः। त्रिपदस्त्रिदशाध्यक्षो महाशृंगकृतान्तकृत्। महावराहो गोविन्दः सुषेणः कनकाङ्गदी। गुह्यो गभीरो गुहनो गुप्तश्चर्यगदाधरः। वैद्यस्वाङ्गोजितकृष्णो दृढसङ्कर्षणोच्युतः। वरुणो वारुणो वृक्ष पुष्कराक्षो महामनाः। भगवान् भगहानंदी वनमाली हलायुधः। आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः। सुधन्वाखण्ड परशुर् दारुणो दक्षिणप्रदः। दिवि स्पृक् सर्वदृक् व्यासो वाचस्पतिरयो निजः। त्रिसामा सामगः साम निर्वाणं भेषजं भिषक्। संन्यासकृच्छमः निष्ठा शान्तिपरायणम्। शुभांगशान्तिदस्रष्टा कुमुदः कुवलेशयः। गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः। अनिवर्तो निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः। श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमतां वरः। श्रीदश्रीशश्रीनिवास श्रीनिधि श्रीविभावनः। श्रीधर श्रीकर श्रेय श्रीमाल्लोक श्रेयाश्रयः। स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः। विजितात्मा विधेयात्मा सत्कीर्ती छिन्न संशयः। उदीर्णः सर्वतश्चक्षुर् अनिशः शाश्वतः स्थिरः। भूषयो भूषणो भूतिर्विशोकः शोकनाशनः। अर्चिस्मान् नर्चितः कुंभो विशुद्धात्मा विशोधनः। अनिरुद्धो प्रतिरथ पद्मयुग्मो युग्मोन्मिता मितविक्रमः। कालनेमी निहावीरः शूरजनेश्वरः। त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः। कामदेवः कामपालः कामी कान्तः कृतागमः। अनिर्देश्य वपुष विष्णुर्वीरोऽनन्तो धनञ्जयः। ब्रह्मण्यो ब्रह्मकृद् ब्रह्म ब्रह्म ब्रह्मविवर्धनः। ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः। महाक्रमो महाकर्मा महातेजा महोरगः। महाक्रतुर्महायज्वा महायज्ञो महाहविः। स्तव्यस्तव्यप्रियस्तोत्रं स्तुतिस्तोतारणप्रियः। पूर्णपूरयिता पुण्यः पुण्यकीर्तिर्नामयः। मनोजवस्तीर्थकरो वसुरेता वसुप्रदः। वसुप्रदो वासुदेवो वसुर्वसुमना हविः। सद्गतिः सत्कृतिः सत्ता सद्भुतिः सत्परायणः। शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः। भूतावासो वासुदेवः सर्वासु निलयो नलः। दर्पहा दर्पदो दृप्तो दुर्धरो धापराजितः। विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान्। अनेकमूर्तिरव्यक्तः शतमूर्तिशताननः। एकोनैकसवखक्की यत्तत्पदमनुत्तमम्। लोकबन्धुरलोकनाथो माधवो भक्तवत्सलः। सुवर्णवर्णो हेमांगो वरांग चंदनांगदी। वीरहा विषमशून्यो धृताशीर चलश्चल। अमानि मानदो मान्यो लोकस्वामी त्रिलोकदृक्। सुमेधा मेधजो धन्यः सत्यभा मेधाधराधरः। तेजो वृषो द्युतिधरः सर्वशस्त्रभृतां वरः। प्रियहो प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः। चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः। चतुरात्मा चतुर्भावश्चतुर्वेद विदेकपात्। समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः। दुर्लभो दुर्गमो दुर्गा दुरावासो दुरारिहा। सुतन्तुस्तन्तुवर्धना। इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः। उद्भव सुंदर सुंदो रत्ननाभः सुलोचनः। अर्को वासनशृंगी जयन्तः सर्वविजयी। सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः। महद्रुदो महागर्ता महाभूतो महानिधि। कुमुद कुंदर कुंद कुंद पर्जन्य पावनो निलः। अमृताशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः। सुलभः सुव्रतः सिद्धः शत्रुजित् शत्रुतापनः। न्युग्रोधान्दुम्बरोऽर्थश्चत्थ श्चाणुरान्ध्रनिषूदनः। सहस्रार्चिः सप्तजिह्वः सप्तैधा सप्तवाहनः। अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः। अणुर्बृहत्कृशस्थूलो गुणभृन्निर्गुणो महान्। अधृतस्वधृतस्वस्थ प्राग्वंशो वंशवर्धनः। भारभृत्कृत् कथितो योगी योगीशः सर्वकामदः। आश्रमश्रमणः श्यामः सुपर्णो वायुवाहनः। धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः। अपराजितः सर्वसहो नियन्ता नियमो यमः। सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः। अभिप्रायप्रियार्होः प्रियकृत् प्रीतिवर्धनः। विहाय सगतिर्ज्योतिः सुरुचिर्हुतभुग् विभुः। रविर्विरोचनः सूर्यः सविता रविलोचनः। अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः। अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः। सनात् सनातनम तमक कपिल कपिरौ रप्यः। स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभृक् स्वस्ति दक्षिणः। अरौद्रकुण्डली चक्री विक्रम्योर्जितशासनः। शब्दतिगः शब्दसः शिशिरः शर्वरीकरः। अक्रूरपेशलो दक्षो दक्षिणः क्षमिणौ वरः। विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः। उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः। वीरः रक्षणस्तन्तो जीवनपर्यवस्थितः। अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः। चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः। अनादिभूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः। जननी जनजन्मादिर्भीमो भीमपराक्रमः। आधारनिलयो धाता पुष्पः सप्रजागरः। ऊर्ध्वगः सत्पथाचार प्राणद प्रणवप्रणः। प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवनः। तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः। भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः। यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः। यज्ञभृद् यज्ञकृद् यज्ञी यज्ञभृग् यज्ञसाधनः। यज्ञान्तकृद् यज्ञगुह्यम् अन्नमन्नाद एव च। आत्मयोनिस्वयं जातो वैखानसायनः। देवीनन्दनः स्रष्टा क्षितीशः पापनाशनः। झाले. घ्या दीदी. शंख बृन्नंद हाँ. की. हाँ. लीजिए दीदी, लीजिए. हा. शंख बृन्नंद की चक्री शारंग धन्वा गदाधरः रथांग पाणी रक्षोभ्यः सर्व प्रहरणायुधः. शंख बृन्नंद की चक्री शारंग धन्वा गदाधरः रथांग पाणी रक्षोभ्यः सर्व प्रहरणायुधः. सर्व प्रहरणायुध ओम नम इति. श्री जय कृष्ण. जय श्री कृष्ण दीदी, खूप छान.